संहन्त्यदग्ध्वा प्रतिजनिजनितं प्रौढसंसारवन्य दूराध्वन्यानधन्यान् महति विनतिभिर्धामनि स्थापयन्ती विश्रान्तिं शाश्वतीं या नयति रमयतां चक्रराजस्य नाभिः संयं नो मुह्यमाना त्रिदिश रिपुदशा साक्षिणी वः श्रुत्वा यन्नाम शब्दं श्रुतिपथकटुकं देवनक्रीडनेषु स्वर्वैरिस्वैरवत्यो भवविवशधियः कातरन्यस्तशाराः मन्दाक्षं यान्त्यमन्दं प्रतियुवतिमुखैः दर्शितोत्प्रासदर्पैः अक्षं सौदर्शनं तत्क्षपयतु भवतां मेधमानां धनायाम् व्यस्तस्कन्धं विशीर्णप्रसवपरिकरं प्रत्तपत्रोपमर्दं सम्यद्वर्षासु तर्षातुरकगपरिषत्पीतरक्तोदकासु अक्षं रक्षस्तरूणामशनिवदशनैरापतन्मूर्ध्नि स्तादस्त्रादीशितुर्वस्तभकितयशसे द्वेषिणां प्लोषणाय दीक्षां सङ्ग्रामसत्रे महति कृतवतो दीप्तिभिः संहताभिः जिह्वाले सप्तजिह्वे दनुजकुलहविर्जिह्वतो नेमि जुह्वा वैकुण्ठास्रस्य कुण्डं महदिव विलसत्पिण्डिका वेदि मध्ये दिश्यद्दिव्यार्धिदेशं पदमिह भवतामक्षतोन्मेषमक्षम् तुङ्गाद्दोराद्रिशृङ्गाद्दनुजविजयिनः स्पष्टदानोद्यमानां शत्रुस्तम्भे रमाणां शिरसि निपततः स्रस्तमुक्तास्थिपुञ्जे रक्तैरभ्यक्तमूर्तेर्विदलनगलितैर्व्यक्तवीरायितार्धेः हर्यक्षस्यारिभङ्गं जनयतु जगतामीडितं क्रीडितं वः उन्मीलत्पद्मरागं कटकमिव धृतं बाहुनायुन्मुरारेः दीप्तान् रश्मीन् दधानां नयनमिव यदुत्तारकं विष्टपस्य चक्रे शार्कस्य यद्वा परिधिरभिदधद्दैत्यहत्यामिव द्राक् अक्षं पक्षे पतित्वा परघटयतु वः तद्धृढिष्टां प्रतिष्ठाम् क्रीडत्प्राक्रोडदंष्ट्राहतिदलितहिरण्याक्षवक्षः कवाटा प्रादुर्भूतप्रभूतक्षतजसमुदितारुण्यमुद्रं समुद्रम् उन्मीलत् किं सुगाभैरुपहसदमितैरंसुभिः संशयघ्नीम् अक्षं चक्रस्य दत्तामघशतशमनं दासुषीं सेमुषीं वः पद्मोल्लासप्रदं यज्जनयति जगति मेधमानप्रबोधाम् यस्यच्छाया समाना लसति परिसरे रोहिणी तारकाग्र्या नानाहेत्युन्नतत्वं प्रकटयति च यत्प्राप्तकृष्णप्रयाणाम् त्रेधा भिन्नस्य धाम्नः समुदय एव तत्पातु वश्चक्रमक्षम् शोचिर्भिः पद्मरागद्रवसमसुषमयि शोभमानावकाशम् प्रत्यग्रासोकरागप्रतिभटवपुषा भूषितं पूरुषेण अन्तःस्वच्छन्दमग्नोत्थितभृगुतनयं क्षत्रियाणां क्षतानाम् आरब्धं शोणितौघः सर इव भवतो दिव्यहेत्यक्षमव्यात् मत्तानामिन्द्रियाणां कृतविषयमहाकाननक्रीडनानां सृष्टं चक्रेश्वरेण ग्रहणधिषणया वारिवद्वारणानां गम्भीरं यन्त्रगर्तं कमपि कृतधियो मन्वते यत्प्रदेयात् अस्थूलां संविदं वः त्रिजगदभिमतस्थूललक्ष्यं तदक्षम्